ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः वरुणः सागरोऽसुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वलोकनमस्कृतः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः धन्वन्तरिर्धूमकेतुरादिदेवो अदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः एतदहं वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः वरुणः सागरोऽसुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्ने सर्वलोकनमस्कृतः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः धन्वन्तरीर्धूमकेतुरादिदेवो अदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः एतदं वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योऽर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः वरुणः सागरोऽसुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्ने सर्वलोकनमस्कृतः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः धन्वन्तरीर्धूमकेतुरादिदेवो अदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं। मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतदं वै कीर्तनीयस्य सूर्यस्यामित तेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योऽर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः वरुणः सागरोऽसुश्च जीमूतो जीवनोऽर्यः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वलोकनमस्कृतः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः धन्वन्तरिर्धूमकेतुरादिदेवो अदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतदं वै कीर्तनीयस्य सूर्यस्यामित तेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योऽर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः। संवत्सरकरो स्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः। वरुणः सागरोऽसुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्ने सर्वलोकनमस्कृतः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातु निषेचिता। मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः। धन्वन्तरीर्धूमकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतदं वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः। संवत्सरकरो स्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः। वरुणः सागरोऽसुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्ने। सर्वलोकनमस्कृतः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातु निषेचिता। मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः। धन्वन्तरीर्धूमकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतदं वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योऽर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः। वरुणः सागरोऽसुश्च जीमूतो जीवनोऽर्यः। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वलोकनमस्कृतः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातु निषेचिता। मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः। धन्वन्तरीर्धूमकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतदं वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः वरुणः सागरोऽसुश्च जीमूतो जीवनोऽर्यः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वलोकनमस्कृतः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः धन्वन्तरिर्धूमकेतुरादिदेवो अदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः एतदं वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च। क्षपायामस्तया क्षणः। संवत्सरकरो स्वस्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः वरुणः सागरोऽसुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्ने सर्वलोकनमस्कृतः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता। मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः। धन्वन्तरीर्धूमकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतदं वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योऽर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः। संवत्सरकरो स्वस्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः वरुणः सागरोऽसुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्ने सर्वलोकनमस्कृतः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता। मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः। धन्वन्तरीर्धूमकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतदहं वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योऽर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः कला काष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः वरुणः सागरोऽसुश्च जीमूतो जीवनोऽर्यः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वलोकनमस्कृतः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः धन्वन्तरिर्धूमकेतुरादिदेवो अदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतदहं वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। ॐ सूर्य अष्टोत्तर शतनामावली स्तोत्रम्। सूर्योऽर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो। बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः। संवत्सरकरो स्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तपोनुदः। वरुणः सागरोऽसुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। सृष्टा संवर्तको वह्ने सर्वलोकनमस्कृतः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातु निषेचिता। मनः सुपर्णो भूतादिः शीघ्रणः प्राणधारकः। धन्वन्तरीर्धूमकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतदं वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा इति। सूर्य अष्टोत्तर शतनामावली स्तोत्रम्।